शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम् भक्तानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां शुभं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं पीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीं श्री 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 जगद्गुरुं आदिशंकराचार्यस्वामिनं रामानुजाचार्यस्वामिनं मध्वाचार्यस्वामिनो नमस्कृत्य प्रार्थनापूर्वक नमस्कारं समर्पयामि। ओम मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। अजमुहूर्त सुमुहूर्तोस्तु। తల్లిదండ్రులకి నమస్కారం చేసుకోండి, తర్వాత గురువులకి నమస్కారం చేసుకోండి, ఇక్కడికి వచ్చిన భక్తులందరికీ నమస్కారం చేసుకోండి। మాతృదేవో భవ పితృదేవో భవ ఆచార్యదేవో భవ అతిథిదేవో భవ। ఆ స్వామివారికి నమస్కారం చేయండి। ఓం నమః विष्णुरक्षे मम अंतरिक्षमदगमस्मलक्ष्यं प्रातःपदान्तामे अस्मिन् अतिदेवात्मति नमादिदस्तात्मजादेवसुमैवेदभूतिः श्रीयावतारामयुद्धपूर्वेष्टाचामदवामदीनाः किं दिदन्तमहाजाने हत्याकोतिष्ठत्यामदसोमेऽस्तु ये नमामिदानातिदवचनः विश्वे देवादोऽधिपदने श्रीवीश्वरे धर्मकृणोर्विश्वे देवादयभिरेषु आत्महितपददामादनं धर्मानदामस्विषुधेतो मराजिनो भक्तिर्मन्यं प्रतिनरं वरसादलब्धो गोपाः परिपालिनस्तु प्रत्युत्तो जन्मजगतस्मनस्ते वैशाच्चपुत्रविभागिने विदु दादाधास्मनान् भुवनस्य व्यक्तुजद्देवमूलविदारमधिमादिजाहुः सुनिजिकलक्ष्मीनाभावहस्तुजद्देवाः